प्रिय भक्तजनों, मंत्र बोध चैनल में आप सभी का हार्दिक स्वागत है। जो मंत्र हम आपके सामने प्रस्तुत कर रहे हैं वो गणेश जी का सबसे शक्तिशाली मंत्र है। इस मंत्र के जाप से प्रतिदिन आयु, अभीष्ट, मनोरथ और धन आदि प्रयोजनों की सिद्धि की प्राप्ति होती है। इस मंत्र को 108 बार श्रवण जरूर करना चाहिए। श्रवण मात्र से आपकी सारी मनोकामना पूरी होगी। मित्रों, यदि आपको हमारा ये चैनल और वीडियो अच्छा लगे तो कृपया वीडियो को लाइक और चैनल को सब्सक्राइब अवश्य करें। विघ्नहर्ता की जय हो। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य आयुः कामार्थ सिद्धे।
विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्।
प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे।
विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्।
प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्य आयुः कामार्थ सिद्धे। विश्वं तस्य भवेद्वश्यं न च विघ्न भवेत् क्वचित्।